कुरु प्रजाभ्यो अभयं न पशुभ्यः सुशान्तिर्भवतु। हरि ओम शांति शांति शांति। जयतु भारतम जयतु संस्कृतम। नमो नमः सर्वेषां कृते पुनः। अति सुंदरम वैदिक मंत्रम। अस्माकं मध्ये ये सदस्याः सन्ति संस्कृत प्रेमिणः संस्कृत अनुरागिणः। केवलम अहम एकम अनुरोधम करोमि। संस्कृत वदनस्य कृते किमपि आवश्यकता नास्ति। संस्कृत वदनस्य कृते केवलम आवश्यकता अस्ति संस्कृत संभाषण शिबिरे आगमनम। आगत्य प्रारंभे यदि कोऽपि वदति ध्यानं दत्वा श्रवणम। प्रथम प्रयासः करणीयः न यत् अहम हिंदी अवगच्छामि वा न अवगच्छामि इति। अस्माकं सौभाग्यः अष्टविंशतितमं शिबिरम्। एतत् शिबिरं तु महर्षि अरविंद घोषस्य स्मृतौ अस्ति। अस्माकं शिबिरस्य विशेषता द्वयम्। प्रथमः, यस्य उपरि शिबिरं चलति तस्य उपरि ज्ञानवर्धनं भवति। यथा अद्यतः 10 दिवसे प्रतिदिनम् अरविंद घोषस्य योगदानं किं कृतवान् महर्षि अरविंद घोषः। केन प्रकारेण वैदिक सभ्यतायाः वैदिक विशेषतायाः संपूर्ण विश्वे प्रचारं कृतवन्तः एते महोदयाः। अतएव अरविंद घोषस्य उपरि सुन्दररूपेण चर्चा चलिष्यति। द्वितीये, संस्कृत वदनस्य कृते आधारः मिलति। प्रतिदिनं यदि वयम् आगच्छामः तर्हि पाठ्यक्रमाः सन्ति 10 दिवसे। प्रतिदिनं किञ्चित् पाठदानं भवति। अतएव वयं श्रुत्वा अनुकरणं कृत्वा लघु बालकः इव व्याकरणं विना शब्दरूप धातुरूपं विना यथा लघु बालकः न माता वदति पिता वदति सः लघु बालकः किं करोति? ध्यानं दत्वा श्रवणं करोति। श्रुत्वा अनुकरणं कृत्वा यथा माता वदति यथा पिता वदति यथा भ्राता वदति सः अपि सम्यक् रूपेण विचारं प्रकटीकरोति इति अस्माकं कृते गौरवस्य विषयः। अस्माकं मध्ये अनेके अत्र विदुष्याः सन्ति, विद्वांसः सन्ति, ये महर्षि अरविंद घोषस्य उपरि विचारं प्रकटीकरिष्यन्ति। अद्य सौभाग्यस्य विषयः महाविद्यालयस्य गुलजार बाग नाम अहं विस्मरणं करोमि। स्वयमेव परिचय दास्यति। अहम् इच्छामि डॉक्टर सुधा यादव महोदया अत्र आगत्य किञ्चित् महर्षि अरविंद घोषस्य उपरि यदि संस्कृते न वक्तुं शक्नोति तर्हि हिंदी अपि वक्तुं शक्नोति, कोऽपि चिन्ता न। परन्तु अत्र तु सर्वे सदस्याः संस्कृते वदन्ति न। अस्माकं मध्ये आगमिष्यति उत्तर प्रदेशे सर्वकारस्य सचिव पदे गृह विभागे डॉक्टर अनिल सिंह महोदय आगमिष्यति, डॉक्टर रागिणी वर्मा महोदय आगमिष्यन्ति। सर्वे शनै आगमिष्यन्ति, चिन्ता न। प्रारम्भं भवति। अद्य अत्र हिंदी भाषा अल्पं प्रयोगः भवति, परन्तु ये प्रवाहरूपेण संस्कृतं न वक्तुं शक्नुवन्ति ते हिंदी अपि किञ्चित् विचारं प्रकटीकर्तुं शक्नुवन्ति। अहम् अनुरोधं करोमि डॉक्टर उषा यादव महोदया हिंदी विभागे महाविद्यालय गुलजार बागे अस्ति, सा किञ्चित् वदिष्यति। डॉक्टर उषा यादव महोदया। पिंटू महोदय। हाँ, नमस्कार सभी सहभागी महानुभावों को। नमस्कार। बहुत अच्छा लग रहा है कि महर्षि अरविंद पर महाविद्यालयस्य नामं कथित्वा पटले आगत्य राजकीय राजकीय महाविद्यालय गुलजार बाग, राजकीय महिला महाविद्यालय गुलजार बाग पटना।
एषा अतिसक्रिया अस्ति न। यत्र हम तत्र गतवान् आसम् संस्कृत दिवस समारोहे, सा अति सम्यक रूपेण सहयोगं कृतवती। सर आप इतना अच्छा बोलते हैं कि आपको सुनने के लिए मैं इस कार्यक्रम में जुड़ जाती हूँ। एकदम मैं जोड़ूंगा ही। भवती यदि भविष्यति तर्हि न अधिकं सुंदरं भविष्यति। कारणं मदन मोहन मालवीय जयंती समारोहे भवती अति सम्यक् रूपेण विचारं प्रकटीकृतवती। तदनन्तरम् अन्य अपि हस्तम् उत्थापयति, सा अपि वदिष्यति। वदतु उषा महोदया। महर्षि अरविंद हमारे विदेश के महान ऋषियों की परंपरा में एक महत्वपूर्ण व्यक्तित्व है। परंतु आध्यात्मिक होने के साथ साथ ये राष्ट्रीय भावना से भी भरे हुए थे और इन्होंने देश को आजाद कराने में, देश के लोगों को जागृत करने में अपने आध्यात्मिक रास्ते का भी प्रयोग किया। आप वीडियो क्यों नहीं खोल रही हैं? वीडियो थोड़ा सा खोलें सभी लोग। रहने दीजिए सर, अभी घर में हूँ। क्या हुआ? कुत्रापि भवती तो शिक्षिका अस्ति, अत्र सर्वे श्रोतुम् इच्छन्ति, कोऽपि चिन्ता न। अच्छा वदतु। और उनके बताए रास्तों पर चलने का प्रयास हम सभी को करना चाहिए। आमतौर पर लोग इन्हें वही आध्यात्मिक गुरु मानते हैं, लेकिन आध्यात्मिक गुरु होने के साथ साथ इन्होंने देश में राष्ट्रीय भावना को भी जागृत किया। ये बात अलग है कि बाद के वर्षों में राजनीति के स्वरूप को देखते हुए ये थोड़ा किनारे हो गए और अध्यात्म की ओर मुड़ गए, परंतु इनके मन से देश की गुलामी, यहाँ के लोगों की दुर्दशा को दूर करने की भावना ये कभी भी समाप्त नहीं हुई। व्यक्ति को अपने व्यक्तित्व को पहचानने में जिस चीज की जरूरत है उसके प्रति इन्होंने लोगों को जागरूक किया। व्यक्ति के तौर पर व्यक्ति की अपनी पहचान क्या होनी चाहिए, उसे कैसे मुक्ति मिलेगी, आध्यात्मिक रास्ते पर चलकर इसका रास्ता उन्होंने हम सभी को दिखलाया। इनका दर्शन पढ़ने लायक है और हम सभी को इनके बताए रास्ते पर चलना चाहिए। इतना ही कहना चाहूंगी सर। मैं देख लूं कि यहाँ बहुत अच्छे अच्छे विद्वान लोग बैठे हैं, तो मैं उनमें सुनने के ख्याल से इसमें जुड़ी हूँ सर। एकदम एकदम अति सुंदरम। अहम अति प्रसन्नोस्मि। भवती यदि आगच्छति, अन्य यदि सदा सामान्य यदि सर्वे सदस्याः आगमिष्यन्ति तर्हि संस्कृत भाषायाः उत्थानस्य कृते, संस्कृत भाषायाः यदि उत्थानं भविष्यति तर्हि हिंदी अन्य भाषा अपि विकासे प्रगति पथं गमिष्यति इति अस्माकं सौभाग्यः। इति अस्माकं सौभाग्य। अस्य अभियानस्य राष्ट्रीय संयोजिका डॉक्टर रागिनी वर्मा महोदया, या सम्प्रति गंगादेवी महिला महाविद्यालयस्य संस्कृत विभागाध्यक्षा अस्ति। एषा महोदया आगन्तुक सज्जनानां कृते स्वागतं करिष्यति, किञ्चित् विचारम् अपि प्रकटिष्यति। नमो नमः। अहम् अनुरोधं करोमि डॉक्टर रागिनी वर्मा महोदया स्वागत भाषण प्रस्तुति करिष्यति, किञ्चित् अरविन्द घोषस्य उपरि अपि संस्कृते विचारं प्रकटीकरिष्यति। संस्कृत श्रवणं परमम् आवश्यकं, कारणं सम्प्रति संस्कृत भाषायाः कृते स्वर्णकालः चलति। अतः अस्मिन् समये यदि वयं न वदामः संस्कृतं तर्हि कथं? रागिनी वर्मा महोदया। कर्पूरगौरं करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। सर्वेभ्यो नमो नमः। आदरणीय उद्घाटनकर्ता, प्रधान संरक्षक च
डॉक्टर अनिल कुमार सिंह महोदय सचिव उत्तर प्रदेशे। भवान् निरन्तरम् आगत्य शिविर सदस्यानां कृते सरलरूपेण संस्कृत वदनस्य कृते उत्साहवर्धनं करोति। भवान् सर्वदा संस्कृत भाषा विकासार्थं चिन्तनं कुर्वन्ति। भवान् अति सरल रूपेण स्वविचार प्रकटी कुर्वन्ति। अहं शिविर पक्षतः भवतः हृदयेन स्वागतं करोमि। मुख्य अतिथि श्री धर्मेन्द्र पति त्रिपाठी महोदय भवान् कथयति प्रारम्भे लघु लघु वाक्यं वदन्तु। शिबिरं सदस्यानां कृते सरल रूपेण संस्कृत वदनस्य कृते उत्साहवर्धनं कुर्वन्ति। भवतः अहं शिबिर पक्षतः हृदयेन स्वागतं करोमि। विशिष्ट अतिथि डॉक्टर अनिल कुमार चौबे महोदय, महेश कुमार मिश्र महोदय, वरिष्ठ पत्रकार साहित्यकार च, श्री परिजात महोदय च, डॉक्टर उषा महोदय अपि। अहं सर्वेषां कृते हृदयेन स्वागतं करोमि। और मुख्य वक्ता रूपेण श्री शैलेंद्र कुमार सिन्हा महोदय, वरिष्ठ संस्कृत प्रचारक। अहं हृदयेन शिविर पक्षतः भवतः स्वागतं करोमि। विशेष रूपेण मम प्रशिक्षक डॉक्टर मुकेश कुमार ओझा महोदय, महासचिव बिहार संस्कृत संजीवन समाज, अति सरल रूपेण संस्कृत वदनस्य कृते पाठदानं करोति। भवतः शिविर पक्षतः अहं हृदयेन स्वागतं करोमि। श्री पिंटू कुमार महोदय, संयोजक, अति सम्यक् रूपेण मंच संचालनं करोति। अहं हृदयेन शिविर पक्षतः स्वागतं करोमि। उपाध्यक्षा डॉक्टर लीना चौहान महोदय, संयोजिका उपासना आर्या महोदय, और सर सौरभ शर्मा महोदय, महेश केवट महोदय, तारा विश्वकर्मा महोदय, सुजाता महोदय, और उग्र नारायण झा महोदय, सर्वेषां कृते अहं शिविर पक्षतः स्वागतं करोमि। सर्वे संस्कृत अनुरागिणा कृते अहं शिविर पक्षतः स्वागतं करोमि। अद्य महर्षि अरविंद घोष अंतरजालीय अंतरराष्ट्रीय घोष स्मृतौ अंतरजालीय अंतरराष्ट्रीय 10 दिवसात्मक संस्कृत संभाषणं शिबिरस्य उद्घाटन समारोह अस्ति। महर्षि अरविंद घोष भारतस्य एक महान दार्शनिक योगी च आसीत्। सर्वप्रथम तो संस्कृत तस्य जन्म 1872 तमे वर्षे अगस्त मासस्य 5मे दिनाङ्के कालिकतायाम् अभवत्। स प्रारम्भे पाश्चात्य शिक्षया शिक्षिता आसीत्। ततः स्वदेश सेवायां प्रवृत्तः। स्वतंत्रता संग्रामे अग्रणी भूमिका निभाई। श्री अरविंद घोष महोदय
घोषा योगस्य ध्यानस्य च क्षेत्रे महान योगदानं कृतवान्। तेन सावित्री नामक महाकाव्य लिखितवान्। यह आध्यात्मिक दृष्ट्या अतीव प्रसिद्ध। तस्य दार्शनिक दृष्टि मानव जीवनस्य उन्नति करणे अद्वितीय स्थानं धारयति। तस्य प्रमुखं सिद्धान्त पूर्णयोग इति कथ्यते। यह मानव जीवनस्य शारीरिक मानसिक आत्मिक उन्नति लक्ष्यं करोति। महर्षि अरविंद पुदुचेरी स्थले श्री अरविंद आश्रम स्थापित। तत्र एव श्री अरविन्दस्य विचार अद्यापि भारतस्य सांस्कृतिके आध्यात्मिके च क्षेत्रे प्रेरणास्रोतः भवन्ति। महर्षि अरविंद घोष वेदेषु अतीव गंभीर दृष्टिकोणं प्रदर्शितवान्। महर्षि वेदानां केवलं धार्मिक कर्मकाण्ड न अपितु आत्मज्ञानं ब्रह्मज्ञानं च उद्घाटयन्ति इति अभिप्रेतवान्। श्री अरविन्दस्य अनुसारं ऋग्वेदस्य मंत्रा केवलं प्रकृति पूजा न अपितु आत्मविद्याया तथा ब्रह्मांडीय चैतन्यस्य रहस्यम् उद्घाटयन्ति। अग्नि वायु आदित्य इत्यादय देवा आंतरिक शक्तीनां प्रतीकानि श्री अरविन्दस्य इमां भविष्यवाणी अग्रे प्रदत्तान् प्रेरक संदेशान् च पठित्वा कस्य सहृदयस्य वेद पठनेच्छा न भवेत्। भारतीयेषु अस्मासु वेदान् प्रति संस्कृत साहित्यं प्रति स्वाभाविकी श्रद्धा वर्तते, किन्तु काठिन्यं रूपं मिथ्या व्याघ्र भयात् वयं तत्र प्रवृत्ता न भवामः। इमां दुर्वस्थां दूरयितुं अस्माभिः श्रीमातुः प्रेरणया स्वकीयं प्रकाशनम् आरब्धम्। तदनुसारेण सा वेद प्रवेश नामक पुस्तकं प्रकाश्यते, यस्य स्वल्पमपि संस्कृत ज्ञानम् अस्ति। सः अत्र प्रदत्तं मंत्राणाम् अर्थं सकृत् पठित्वा पुनः तस्य पठनस्य आवश्यकताम् अनुभवेत्। तस्यार्थे मंत्राणां पठनं मननं च पर्याप्तं स्यात्। वेद जो ये है उनका स गायत्री मंत्र परम सत्यस्य ज्योतिर्मयी शक्ति, ऐसा दिव्य ज्ञानम मंत्र। गायत्री मंत्र परम सत्यस्य ज्योति अस्मदन्त स्थितां विविध स्तरान् प्राप्यन्ति। ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ऋग्वेद का ये है। और देवस्य सवितु तत्वरेण्यं भर्ग धीमहि यः न धियः प्रचोदयात्। सवित्री देवस्य यानी अर्थात सूर्य देवस्य तत्वरेण्यं वर्णीयं ज्योति ध्यायेम धारेम च यत् अस्माकं बुद्धि विचारान् च प्रेरयेत्। सवित्री तत्वरं रूपं परस्य ज्योति धीमहि यत् न सत्येन दीपयति। सवित्री देवस्य सत्य अर्थात
सत्य सूर्यस्य तत्प्रसिद्धं श्रेष्ठं कल्याणतमं वर्णीय रूपं धारेयं च परमेश्वरस्य ज्योतिरेव सवितु वर्णीयं रूपं तदेव अस्मान् सत्येन प्रदीप्तान् कुर्यात्। तस्य ये मंत्र अस्ति ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। तो ततः परम ब्रह्म पूर्णम इदं जगत रूपम ब्रह्म अपि पूर्णम इदं जगत रूपम ब्रह्म तस्मात् परम ब्रह्माण अद्भुतम पूर्णात् पूर्णस्य ग्रहणेन पूर्णात् पूर्णस्य ग्रहणेन पूर्णम एव अवशिष्टम भवति। धन्यवाद। जयतु भारतम जयतु संस्कृतम। अति सुंदरम। अस्य अभियानस्य राष्ट्रीय संयोजिका डॉक्टर रागिनी वर्मा महोदया या सम्प्रति गंगादेवी महाविद्यालय संस्कृत विभागाध्यक्षा अति सम्यक् रूपेण अरविंद घोषस्य विचारस्य प्रकटीकृतवत्यः। भवन्तः पश्यन्तु, यदि अस्माकं मध्ये चर्चा न चलिष्यति तर्हि कथं वयं ज्ञातुं शक्नुमः अरविंद घोषस्य महर्षि अरविंद घोषस्य केन प्रकारेण भारते न केवलं भारते विश्वमञ्चे वेदानां प्रचारं कथं कृतवन्तः। इतः अनन्तरम् अहम् इच्छामि उग्रनारायण झा महोदयः किञ्चित् विचारं महर्षि अरविंद घोषस्य उपरि प्रकटीकरिष्यति। अयि भो सदस्याः, संस्कृते श्रवणं ध्यानं दत्वा श्रवणं, यदि वयं ध्यानं दत्वा श्रवणं करिष्यामः तर्हि अवश्यमेव लाभं प्राप्तं भविष्यति। संस्कृते ज्ञानम आवश्यकम, संस्कृते वचनम आवश्यकम, संस्कृते विचारम भवेत् तर्हि अर्थबोधनम। संस्कृत हिंदी, हिंदी त संस्कृतम। एकं मम निवेदनम अस्ति, अनेके सदस्याः सन्ति ये वीडियो पिहितं कृत्वा गौरवम् अनुभवं कुर्वन्ति। अत्र तु स्थानं यदि अन्तर्जालीय शिबिरं भवति तर्हि वीडियो उद्घोटनं भवति तर्हि प्रत्यक्ष रूपेण लाभः मिलति। एक दो सदस्याः यदि विशेष रूपेण किंचित कारणात् वीडियो उद्घोटने कष्टे अस्ति तर्हि तु चिंता न, परंतु अत्र अहं पश्यामि प्रतियोगिता चलति न। यदि तस्य वीडियो पिहितम् अस्ति तर्हि अहमपि करिष्यामि इति न। अंतर्जालीय द्वारेण यदि चर्चा चलति तर्हि वीडियो उद्घोटनं भवति तर्हि प्रत्यक्ष अनुभवं भवति, तर्हि अधिकाधिक लाभः मिलति। अतएव शिविर सदस्यानां कृते विशेष रूपेण तु अहं न कथयामि, ये विशिष्ट अतिथयः सन्ति किंचित समस्या अस्ति, परंतु ये शिविरे सन्ति, ये ज्ञानस्य कृते आगच्छन्ति, ये संस्कृत प्रवाह रूपेण वदनस्य कृते आगच्छन्ति, यस्य कृते संस्कृत परमम् आवश्यकम् अंतर्वीक्षा मध्ये परीक्षायां कृते GRF मध्ये वा UPSC मध्ये वा अन्य परीक्षायाः कृते वयं जानीमः संस्कृतस्य केवलम् एकं कार्यं करणीयम्, हिन्दीतः संस्कृतं संस्कृततः हिंदी। वयम् अवगच्छामः वा न अवगच्छामः, एतस्य कृते आधुनिको भव संस्कृतं वद अभियानं निरन्तरं चलति। 28तमं 28वां एतत् शिबिरम् अस्ति इति ईश्वरस्य कृपा, प्रभो कृपा अस्ति, तर्हि तु निरन्तरं शिबिरं भवति। अतः मम नम्र निवेदनम् अस्ति, अस्मिन् शिबिरे ये सन्ति विशेष यदि कारणं नास्ति तर्हि अवश्यमेव वीडियो उद्घोटनं कृत्वा ध्यानं दत्वा वचनं शृण्वन्तु, अधिकाधिक लाभः। उग्रनारायण झा महोदय। आत्मा त्वं गिरिजामति सहचरा प्राणा शरीरं गृहं
सुजाते विषयोपभोगरचना निद्रा समाधिय स्थितिः संचारः प्रदयो प्रदक्षिणविधि स्तोत्राणि सर्वा गिरो यद्यत् कर्म करोमि तदखिलं शंभो तव आराधनम्। सर्वत्र संस्कृतम एवं बिहार संस्कृत संजीवन समाज पटना तथा आधुनिको भव संस्कृतम बदा अभियान अंतर्गते महर्षि अरविंद घोष अस्मृतो अंतर जालीय 10 दिवसात्मक अंतरराष्ट्रीय संस्कृत संभाषण शिविरस् अद्य निरन्तरम् विसन्ति शिविरः अस्ति। अद्य अष्टाविंशति शिविरस्य उद्घाटन समारोहः अस्ति। अहं सर्वप्रथम अस्माकं गुरुप्रवरः यः अस्माकं शिविरस्य आधारस्तम्भः अस्ति तस्य प्रति हृदयेन आभारं प्रकटकृत्वा बारंबारं प्रणिपातं करोमि अर्थात् प्रणमामि। तदनन्तरं शिबिरस्य राष्ट्रीय संरक्षकः डॉक्टर अनिल सिंह महाभागः प्रति सर्वदा हृदयस्य उद्गारं प्रकटकृत्वा हृदयेन साधुवादं ददामि, नमस्कारं करोमि। इतः अनन्तरम् अस्माकं शिबिरस्य मार्गदर्शकः आधारः च डॉक्टर धर्मेंद्र प्रतीक त्रिपाठी महोदय प्रति तथा डॉक्टर मिथिलेश झा महाभाग प्रति श्रद्धा अर्पितं कृत्वा बारंबारं प्रणमामि। अद्य महर्षि अरविंद घोष अर्थात भारतीय दार्शनिक एवं एषः महान योगी उपरि किंचित वक्तुम् इच्छामि। एषः महापुरुषस्य जन्म भारत देशे वंग प्रान्तस्य कोलकाता नगरे 15 अगस्त 1872 ईस्वीतमे अभवत्। एषः महाभागस्य जनन्या नाम स्वर्णलता देवी तथा जनकस्य नाम कृष्णा घनघोषः आसीत्। धर्मपत्नी नाम मृणालिनी देवी आसीत्। एषः महाभागस्य शिक्षा कैम्ब्रिज विश्वविद्यालये अभवत्। एषः महाभागस्य जनकः कुशल डॉक्टर आसीत्। जीवनस्य प्रथम चरणे अर्थात युवावस्था मध्ये एषः महाभागः क्रांतिकारी मध्ये सहभागित्वं कृतवान्। तदनन्तरम् एषः महान योगी भूत्वा भारतीय आध्यात्मिक दर्शनस्य विशद अध्ययन कृत्वा तथा भगवान श्री कृष्णस्य असीम कृपावशात् श्रेष्ठतम पथ प्रदर्शक अभवत्। एषः महापुरुषः एकः आश्रमस्य स्थापना पाण्डिचेरी मध्ये कृतवान्। महर्षि अरविन्दस्य जनकः डॉक्टर कृष्णघन घोषः यथा अरविन्द 7 वर्षे आसीत् प्रारम्भिक शिक्षा ग्रहणं कर्तुम् आङ्ग्लदेश अर्थात इंग्लैंड प्रेषितवान्। सः मात्र 18 वर्षेषु अवस्थायाम् ICS परीक्षा उत्तीर्ण कृतवान्। इतः अनन्तरम् आंग्ल भाषाया, जर्मन भाषाया, फ्रेंच भाषाया, ग्रीक तथा इटालियन भाषासु प्रवीणता प्राप्त कृतवान्। किन्तु तत्रतः स्वदेशे आगत्य राष्ट्रस्य सेवायाम् अर्थात देशभक्ति प्रति आसक्तः भूत्वा बरोदा नरेशस्य रियासत मध्ये शिक्षा शास्त्री रूपेण कार्यं कृतवान्। तदनन्तरं प्राध्यापक, वाइस प्राचार्य, निजी सचिवः रूपेण कार्यं कृतवान्। तत्र सहस्रयुवानाम् अपि क्रान्तिद्रष्टा रूपेण दीक्षित कृतवान्। ब्रिटिश सर्वकारः एषः महाभागस्य क्रान्तिकारी विचारेण
अत्यधिकम् आतंकितं कृतवान्। 2 मई 1908 ईस्वी तमे 4 सद्युवानां मध्ये अरविन्दः अलीपुर कारागारे बन्दी कृतवान्। कारागारमध्ये आध्यात्मिक चिन्तनं कृतवान्। तत्र एकं घटना अस्ति। भगवान् श्रीकृष्णः दर्शनं दत्तवान्। तदनन्तरं केवल आध्यात्म तथा योग विद्या उपरि सर्वदा स्वाध्याय कृतवान्। तत्पश्चात् आध्यात्म संसारे आगत्य स्वविचारद्वारेण राष्ट्रस्य उत्थानं प्रति सर्वदा समर्पितम् आसीत्। एषः महापुरुषस्य महान् रचना अस्ति द मदर लेटर्स ऑन योगा, सावित्री, योग समन्वय, दिव्य जीवन, यौगिक साधन, वंदे मातरम, फ्यूचर पोइट्री, कारा मध्ये जी कहानी लिखितवान, जेल कथा, धर्म ओ जातीयता, धर्म एवं राष्ट्रीयता, अरविंदेर पत्र। एतस्मिन् मध्ये हिंदी भाषायाम् अंतर्गते दिव्य जीवन, सावित्री, योग समन्वय, माता, भारतीय संस्कृति के आधार, वेद रहस्य, केन एवं अन्यान उपनिषद, ईशोवास्योपनिषद तथा गीता प्रबंध। एतस्मिन् मध्ये सावित्री, माता तथा गीता प्रबंध एषः महाभागस्य अमूल्य कृति आसीत्। एवं प्रकारेण इतः अनन्तरं संपूर्ण शिक्षा इंटीग्रल एजुकेशन अपि अमर कृति अस्ति। अमर योगी श्री अरविन्दस्य महाप्रयाण दिसंबर 1950 तमे वर्षे अभवत्। एषः महाभागस्य प्रभावः न केवलं भारत भूमौ अपितु दर्शन शास्त्रस्य उपरि संपूर्ण विश्वे यः विद्वांसः सन्ति अनुकरणं करोति। एषः महापुरुष केवल महान कवि न अस्ति, परंच गुरु च अपि आसन्। जयतु भारत, जयतु संस्कृतम्। नमः महोदय, सर्वेषां कृते नमो नमः। अति सुंदरम। भवान तो बृहद रूपेण न ज्ञानम दत्तवान महर्षि अरविंद घोषस्य उपरि। कदा महोदय किं कृतवान, केन प्रकारेण अस्माकं मध्ये अरविंद घोषस्य चर्चा ते इति तु आवश्यकम्। अस्माकं देशे अनेके महापुरुषाः अभवन्, तस्य उपरि चर्चा न चलिष्यति तर्हि वयं कथं ज्ञातुं शक्नुमः के महापुरुषाः किं कृतवन्तः सन्ति। अतएव प्रति महापुरुषस्य उपरि ये संस्कृते सनातन धर्म संस्कृतेः उत्थानस्य कृते कार्यं कृतवन्तः सन्ति, तस्य स्मृतौ शिबिरं चलति। प्रति शिबिरं नूतन शिबिरं लगति, कारणं पृथक पृथक चर्चा भवति। अहम् इच्छामि अत्र सुजाता घोषः न अरविंद घोषस्य परिवारस्य अस्ति वा नास्ति अहं न जानामि, परन्तु घोषः तु टाइटल अस्ति न। अतएव सुजाता घोष न सिक्किम न असमतः अस्माकं मध्ये अस्ति। एषा अपि किञ्चित् विचारं प्रकटीकर्तुम् इच्छति। एषा पूर्वं कथयति, महोदयः अहम् अपि सुजाता घोषः अस्मि, अहं कि चिन्ता न करणीया, भवती अपि अरविंद घोषस्य उपरि, महर्षि अरविंद घोषस्य उपरि विचारं प्रकटीकरिष्यति। एषा संस्कृत शोधछात्रा अस्माकं मध्ये विचारं प्रकटीकरिष्यति। सुजाता घोष। नमो नमो महोदय। महोदय अहं अद्य पठित्वा न आगमिष्यामि, अहं श्वः वदिष्यामि महोदय निश्चयेन।
एकवाक्यं द्वैवाक्यं वदतु कथयति मम टाइटल घोषः अस्ति तर्हि तु वदनम् आवश्यकं, किञ्चित् अपि वदतु, चिन्ता न करणीया न। महोदय। अच्छा, स्ववदिष्यति तर्हि सम्यक् रूपेण न ध्यानं इतः अनन्तरम् अस्माकं मध्ये अस्य अभियानस्य उपाध्यक्षा डॉक्टर लीना चौहान महोदया अस्ति। एषा अपि विदुषी न जानाति। अहम् इच्छामि डॉक्टर लीना चौहान महोदया अपि किञ्चित् विचारं करोतु। अत्र तु न अहम् एकवाक्यं कथयामि इतः पूर्वम्। अत्र अत्र एक संस्था निर्माणम् अभवत्, आधुनिको भव संस्कृतं वद। अस्य संस्थायाः एकमात्र उद्देश्यमस्ति कथं वयं संस्कृतं वदामः। अस्माकं महापुरुषाः ये संस्कृतस्य कृते न भारतीय संस्कृतिः कृते देशस्य रक्षणार्थं वा राष्ट्रभक्तियुक्ताः ये सन्ति तस्य स्मृतौ कार्यं भवेत्, तर्हि वयं किञ्चित् अपि कर्तुं शक्नुमः। अर्थात आधुनिको भव संस्कृतं वद अभियानस्य एकमात्र उद्देश्यमस्ति जने जने गृहे गृहे वयं सम्पूर्ण भारतीया न विश्वस्य जनाः केन प्रकारेण वयं प्रवाहरूपेण वक्तुं शक्नुमः संस्कृतं, एतस्य कृते अभियानं प्रचलति। अस्य अभियाने ये जनाः हृदयेन सहयोगं कुर्वन्ति, मुख्यरूपेण आगत्य संस्कृतवदनस्य कृते प्रयासं कुर्वन्ति, ते तु धन्यवादार्हः, स्वागतयोग्याः। वयं हृदयेन स्वागतं कुर्मः। अहम् इच्छामि डॉक्टर लीना चौहान महोदया किञ्चित् विचारं प्रकटीकुर्वन्तु। महोदय, सर्वेभ्यो नमो नमः। अद्य आधुनिको भव संस्कृतं वद अभियानस्य अन्तर्गते महर्षि अरविन्द स्मृत्यौ अन्तर्जालीय अन्तर्राष्ट्रीय 10 दिवसात्मक संस्कृत संभाषण शिविरस्य उद्घाटन सत्रः अस्ति। अहम् अधिकं तु न जानामि अरविन्द घोषस्य उपरि, किन्तु अवश्यमेव वक्तुम् इच्छामि। महर्षि अरविन्दः एकः महान् आदर्शवादी, यथार्थवादी च व्यक्तित्ववान् आसीत्। सः महान् दार्शनिकः, योगी च अपि आसीत्। तस्य दर्शनः रचनात्मक दर्शनः, सर्वांगयोग दर्शनः अस्ति। महर्षि अरविन्दः जन्मः 1872 ईस्वी तमे अगस्त मासस्य 15 दिनाङ्के कलकत्ता नगरे बंगाल परिवारे अभवत्। तस्य पितुः नाम कृष्ण धन घोषः। सः एकः प्रसिद्धः वैद्यः अस्ति, तथा मातुः नाम स्वर्णलता देवी आसीत्। यौवने अरविन्द घोषः 5 वर्ष अवस्थायां मध्ये दार्जिलिंग मध्ये शिक्षा गृहीतवान्। तदनन्तरं 7 अवस्थायां मध्ये इंग्लैंड मध्ये गतवान्। ततः दर्शनशास्त्र उपरि अध्ययनं 18 वर्ष मध्ये कृतवान्। अरविन्द घोष महोदय यौवने सः स्वातंत्र्य संघर्षे क्रांतिकारी रूपेण भागं गृहीतवान्, परन्तु सः योगी भूत्वा पाण्डिचेरी नगरे आश्रमस्य स्थापना कृतवान्। सः कविः, गुरु च आसीत्। अरविन्द घोषस्य ज्ञान वेदस्य उपरि अतीव महत्वपूर्ण। यदि कोऽपि छात्र अथवा छात्रा वेद मध्ये यदि शोध कार्यं करिष्यति या करिष्यन्ति, दर्शन मध्ये अरविन्द घोषस्य वेद विज्ञान वीथिका, वेद रहस्य एकपि पुस्तकं च अवश्यमेव पठनीयं। कारणं
तस्य पुस्तक मध्ये अतीव गुणतम ज्ञानः अस्ति। वेदस्य मंत्र शब्द यदि गुण अर्थ न जानन्ति तर्हि वेद मंत्रस्य ज्ञानं सम्यक् रूपेण न ज्ञास्यति। अतएव अरविंद घोषस्य मनोवैज्ञानिक रूपेण अपि पुस्तक मध्ये ज्ञानं लिखितवान्। धन्यवाद महोदय। जयतु भारतम, जयतु संस्कृतम। वाह, अति सुंदरम। भवती कथयति अहं किमपि न वदामि, अल्पं वदामि, न जानामि, परन्तु भवती सुंदर रूपेण उक्तवती। अति सुंदरम इति अस्माकं सौभाग्य। अस्य कार्यक्रमस्य मुख्य अतिथि रूपेण अस्माकं मध्ये धर्मेन्द्रपति त्रिपाठी महोदय अस्ति। उद्घाटनकर्ता रूपेण डॉक्टर अनिल कुमार सिंह, यह संप्रति उत्तर प्रदेश सर्वकारे गृह विभागे सचिव पदे अस्ति। अहम इच्छामि किंचित यदि कार्यं धर्मेन्द्रपति त्रिपाठी महोदय अस्ति तर्हि प्रथमे वदिष्यति वा अनिल सिंह अनन्तरं। शीघ्रं गमनम् इच्छति धर्मेन्द्रपति त्रिपाठी महोदय। अनिल सिंह अनन्तरं भवान् वदिष्यति। ओके ओके, अनिल सिंह अनन्तरं भवान्। अस्य कार्यक्रमस्य उद्घाटनकर्ता रूपेण अस्माकं मध्ये अस्य संस्था प्रधान संरक्षकः, ये सम्प्रति उत्तर प्रदेश सर्वकारे गृह विभागे विशेष सचिव रूपेण कार्यरताः सन्ति इति अस्माकं सौभाग्यः आगताः सन्ति। अहम् अनुरोधं करोमि डॉक्टर अनिल सिंह महोदय आगत्य उद्घाटनकर्ता रूपेण विचारं प्रकटीकरिष्यन्ति। तदनन्तरं मुख्य अतिथि रूपेण धर्मेन्द्रपति त्रिपाठी महोदय, यह अपि उत्तर प्रदेश सर्वकारे पेंशन विभागे न संयुक्त निदेशक पदे सन्ति, अस्य अभियानस्य संरक्षक रूपेण सन्ति। अहम् आह्वानं करिष्यामि। प्रथमः डॉक्टर अनिल सिंह महोदय अस्य कार्यक्रमस्य उद्घाटनकर्ता रूपेण प्रेरणादायक विचारं प्रकटीकुर्वन्तु। हृदयेन स्वागतम्। ॐ विश्वानि देवशवितरदुरितानि पराशुव यद्भद्रं तन्नयाशुव। अत्र समुपस्थितास्माकं मित्रवर्यः मुकेश ओझा महाभाग, धर्मेन्द्रपति त्रिपाठी महोदय, अनिल चौबे महाभाग, अस्माकं समस्त संस्कृतानुरागिणः, अत्र भगिन्यः, आचार्याः। अस्माकं सौभाग्यमिदं यत् अस्माकं निरन्तरं शिबिरमिदं सम्प्रति अद्य शुभारभते। अस्माकं शिबिरम् इदं महर्षि अरविन्दस्य स्मृतौ आयोजितं वर्तते। वयं जानीमः यत् महर्षि अरविन्दः आधुनिक भारतवर्षे सर्वाधिक मेधावी दार्शनिक रूपेण स्वीक्रियते। तस्य विभिन्न योगेषु समन्वयः तथा च पूर्णतां प्रति तस्य दर्शनम् अस्माकं मानवजीवनस्य लक्ष्यमेव यत् अस्माकं जीवनं दिव्यं भवेत्। रव मध्ये समस्या तां परित्यज्य मानवताम् आश्रितव्यं। ततः परं मानवे देवत्वस्य अवतरणम्। रव आगच्छति? हाँ, आगच्छति रव आगच्छति। सम्यक् आगच्छति? हाँ, सम्यक् आगच्छति। अस्माकं संस्कृतशिबिरस्य वैशिष्ट्यं वर्तते यत् अस्माभिः संस्कृतस्य अपि अभ्यासः क्रियते, तथा च प्रत्येकस्मिन् शिबिरे एकस्य महापुरुषस्य अथवा देवस्य स्मृतौ आयोजनं भवति, येन अस्माकं
शिबिरे नवीनता भवति तथा नवीन ज्ञानस्य द्वारम् उद्घाटितं भवति। अस्मिन् क्रमेण एव अस्माकं विभिन्न दर्शनेषु शिबिरम् आयोजितं तथा च ये मुख्य देवताः सन्ति तान् आधृत्य अपि तेषां स्मृतौ सञ्चालितं तथा च ये मुख्य दार्शनिकाः सन्ति वैज्ञानिकाः सन्ति तेषां स्मृतौ अपि शिबिरं सञ्चालितम्। अधुना महर्षि अरविन्दस्य उपरि शिबिरमिदम् अतीव लाभकरः भविष्यति। सर्वे जनाः महर्षि अरविन्दस्य दर्शनं सम्यक् रूपेण अधीत्य तस्मिन् परिचर्चां करिष्यन्ति। अनेन अस्माकं जीवनस्य दिव्यता प्राप्तौ अतीव साहाय्यं प्राप्तं भविष्यति। अस्माकं जीवनं दैवी गुणानां धारणात् एव दिव्यं भविष्यति। अस्माकं मध्ये यत् काम क्रोध लोभ मोह अहंकार ईर्ष्या आलस्य आदि ये दुर्गुणाः सन्ति तेषां सम्पूर्णरूपेण परित्यागं कृत्वा दैवी गुणानां धारणं करणीयम् अस्ति। अस्माकं गीता मध्ये अपि सम्यक् रूपेण दैवी आसुरी सम्पद विभाग रूपेण सम्यक् तत्र दर्शितं वर्तते। अभयं सत्व संशुद्धि ज्ञान योग व्यवस्थिति दानं दमश्च यज्ञश्च स्वाध्याय तप आर्जवम् अहिंसा सत्यम क्रोध त्याग शांति अपैशुनम दया भूतेषु आलोलोकत्वं मार्दम ह्रीरा चापनम तेज क्षमा धृति शौचम अद्रोहो नातिमानिता संपदम दैवीम अभिजातस्य भारत इति रूपेण अस्माकं दैवी गुणानाम् अत्र प्रख्यापनं वर्तते। तथा च अस्माकम् अष्टांग योगे अपि यम नियम रूपेण अहिंसा सत्यास्त्या ब्रह्मचर्य परिग्रह यमः शौच संतोष तपस्वाध्याय ईश्वर प्रणिधानानि नियमाः इति रूपेण अस्माकं दिव्यत्वस्य कृते आवश्यक यम नियमानां प्रख्यापनं वर्तते। तथा च अस्माकं धर्मस्य परिभाषायामपि धृति क्षमा दमो अस्तेयं शौचम इंद्रिय निग्रह धीर विद्या सत्यम क्रोधो दशकम धर्म लक्षणम इति धर्म लक्षणेषु अपि अस्माकं जीवनस्य दिव्यता कृते सर्वगुणानां समावेशः वर्तते। पुनः च धर्मस्य परिभाषायामेव आगच्छति यतो अभ्युदय निःश्रेयः सिद्धि स धर्मः अर्थात अस्माकं जीवनं सम्पूर्णरूपेण सर्वांगीण विकास पथे प्रचले सर्वगुणानाम् आधानम् अस्माकं हेतु संस्कृतं जयतु भारतम्। अति सुंदरम डॉक्टर अनिल सिंह महोदयः न स्पष्ट रूपेण विचारं प्रकटीकृतवन्तः। महर्षि अरविंद घोषस्य दार्शनिक रूपेण एते महोदय स्थापितं कृतवान्। न गुणानां तु युक्ताः आसन् अरविंद घोषस्य। विशेष रूपेण दर्शन क्षेत्रे अरविंद घोषस्य योगदानम् अति महत्वपूर्णं। निरन्तरं चर्चा चलिष्यति अरविंद घोषस्य उपरि इति मम मित्रस्य विचारं। धर्मस्य परिभाषा अपि एते दत्तवन्तः। न इतः अनन्तरम् अहम् इच्छामि अस्य अभियानस्य संरक्षक डॉक्टर धर्मेन्द्रपति त्रिपाठी महोदय ये सम्प्रति कार्यरताः सन्ति संयुक्त निदेशक पदे उत्तर प्रदेश सर्वकारे। मम मित्रम् अहम् आह्वानं करोमि मुख्य अतिथि रूपेण विचारं प्रकटीकुर्वन्तु। धर्मेन्द्रपति त्रिपाठी महोदय। सर्वेभ्यो नमो नमः। मम मित्रवर्याः श्री अनिल सिंह महोदय, श्री मुकेश ओझा महोदय, श्री अनिल चौबे महोदय, श्री मिथिलेश झा महोदय, भवद्भ्यः नमस्करोम्यहम्। संस्कृत भाषायाः प्रचार प्रसाराय कृते आधुनिको भव संस्कृतं वद इत्यस्मिन् अभियानान्तर्गते महर्षि अरविन्दो घोषस्य स्मृतौ अंतर्जालीय 10 दिवसात्मक अंतरराष्ट्रीय संस्कृत संभाषण शिविरे उपस्थिताः सर्वे संस्कृतानुरागिणः विद्वांसः विदुष्यः आचार्याः शोधछात्राः मम भ्रातरः भगिन्यश्च हस्तौ योजयित्वा अहं नमस्करोमि। वयं
अति सौभाग्यशालिनः स्मः यत् अयोध्यानगर्यां राममन्दिरस्य वर्धापन दिवसस्य शुभे दिवसे अन्तर्जालीयमाध्यमेन महर्षि अरविन्दो घोष स्मृतौ संस्कृत सम्भाषण शिविरे प्रतिभागयामः। अद्य तु अयोध्यानगर्यां भव्य राम मंदिरे राम विग्रह स्थापन संबद्धस्य प्राणप्रतिष्ठायाः वर्षमेकम् अनन्तरम् ऐतिहासिके शुभे दिवसे त्रिदिवसात्मक भव्य रंगारंगम कार्यक्रमाणि आयोज्यन्ते। अस्मिन् शुभावसरे विश्वपर्यन्तं सर्वे भक्तजनाः सनातनाः राममयं भूत्वा अत्यधिको ऊर्जावन्तः दृश्यन्ते। अहमपि मर्यादा पुरुषोत्तम श्रीरामं प्रति मुहुर्मुहुः साष्टांग दण्डवत् भूत्वा प्रणमामि। अनन्तरम् अहम् आधुनिक भारतवर्षस्य प्रसिद्धतमः दार्शनिकः अरविन्द घोषं प्रति अन्तःस्थलेन प्रणमामि। अस्य महाभागस्य जन्म 15 अगस्त 1872 तमे वर्षे कोलकाता नगरे अभवत्। अरविन्द घोषस्य पितुः नाम डॉक्टर कृष्णधन घोषः, मातुः नाम स्वर्णलता देवी च आसीत्। श्री अवधेयास्पदमिदं यत् श्री रवीन्द्रनाथ टैगोर महाभागः प्रोफेट ऑफ नेशनलिज्म इत्यस्य विशेष सारगर्भित शब्दस्य प्रयोगः अरविन्द महोदयस्य कृते कृतवान् अस्ति। प्रोफेट ऑफ नेशनलिज्म, राष्ट्रवाद का पैगंबर, हिंदी भाषायां राष्ट्रवाद का पैगंबर, आंग्ल भाषायां प्रोफेट ऑफ नेशनलिज्म। स परतंत्र भारतवर्षस्य स्वातंत्र्य संग्रामस्य प्रमुख नेता अपि आसीत्। बहुआयामी व्यक्तित्वस्य प्रकाशपुंज स्वरूप एषः महाभागः योगी रहस्यवादी गुरु भूत्वा अप्रतिम लेखन कलायाः भारत मातरं प्रति सेवाम् अकरोत्। स्वनामधन्य एष महाभाग लेटर्स ऑन योगा काव्यकृतिः, सावित्री योग समन्वयः, दिव्य जीवनः, फ्यूचर पोएट्री, द मदर, द लाइफ डिवाइन बहवः पुस्तकानि रचितवान्। भारतीय स्वातंत्र्य संग्रामस्य इतिहासे अपि एष महाभागस्य नाम स्वर्णाक्षरे उल्लिखितोऽस्ति। स श्री बाल गंगाधर तिलकस्य नेतृत्वे भारतीय स्वातंत्र्य संग्रामे अपि स्व अमूल्यं योगदानं कृतवान्। पश्चादपि लाला लाजपत राय बिपिन चन्द्रपालयोः प्रमुख समर्थकः भूत्वा स्वातंत्र्य संग्रामे अधिकाधिकं जनानां योजनस्य कृते मुखर शब्देन आहूतवान्। भारत मातरः महान् सपूतः एषः महाभागस्य योगदानम् अमूल्यम् इति मत्वा वयं सर्वा वा वक्तारः शत नमनं कुर्मः, श्रद्धासुमनस्य च अर्पणं कुर्मः। भारतीय संस्कृति सभ्यतयोः मूलाधार संस्कृत स्तंभं संस्कृत विद्यते। सम्प्रति संस्कृत वाङ्मयस्य संरक्षणं प्रचारं प्रसारं तु अतीव आवश्यकम्। शिबिरमाध्यमेन मम मित्रं श्री मुकेश ओझा महोदय दिवस प्रतिदिवसम् अन्तर्जालीय माध्यमेन
भौतिक रूपेण च अतीव सरल सरस रुचिकर रूपेण पाठदानं करोति। नूतन शिविर सदस्यानां कृते मम नम्र निवेदन अनुरोधः अस्ति यत् प्रतिदिने अन्तर्जालीय माध्यमेन शिविरे उपयुज्य ध्यानं दत्वा पाठदानं गृह्णन्तु, शृण्वन्तु। प्रथमं शनैः शनैः ध्यानं शनैः शनैः लघु लघु वाक्यविन्यासं मनसि कुर्वन्तु, पश्चात् सम्भाषणं कुर्वन्तु। संस्कृत वदनं कष्टसाध्यं नास्ति, अभ्यासेन सर्वं संभवति। अहमेव ज्वलन्तम् उदाहरणं प्रस्तौमि। धन्यवादः। जयतु भारतम, जयतु संस्कृतम। अति सम्यक विचारः धर्मेन्द्रपति त्रिपाठी महोदय सर दत्तवन्तः। एते महोदया तु स्पष्ट रूपेण कथितवन्तः अरविंद घोषस्य योगदानं न केवलम् एक क्षेत्रे अपितु अनेक क्षेत्रे सन्ति। न बाल गंगाधर तिलक महोदयस्य नेतृत्वे देशस्य न भारतस्य स्वतन्त्रता संग्रामे अपि योगदानम् अमूल्यम् अस्ति। अतएव अस्माकं कृते यदि वयं न स्मरणं करिष्यामः अरविंद घोषस्य तर्हि तु अस्माकं जीवनम् अपि व्यर्थं। कारणम् एते महोदयाः न केवलं भारतवर्षे विदेशे गत्वा अपि न वेदानां महत्त्वस्य उपरि विचारं प्रकटीकृतवन्तः इति गौरवस्य विषयः। अहम् अति प्रसन्नः। मम मित्रं सम्यक् रूपेण पूर्वम् अनिल सिंह महोदयः विचारं प्रकटीकृतवन्तः। तदनन्तरं धर्मेन्द्रपति त्रिपाठी महोदय, पूर्वे तु लीना चौहान महोदया, डॉक्टर रागिनी वर्मा महोदया, उग्रनारायण झा महोदया, डॉक्टर उषा यादव महोदया, अनेके विद्वांसः अत्र ये सन्ति। ते अपि विचारं कृतवत्यः इति अस्माकं कृते गौरवस्य विषयः। इतः अनन्तरम् अस्माकं मध्ये मम मित्रं डॉक्टर अनिल चौबे बक्सरिया महोदय अस्ति। एते महोदया तु गीतद्वारेण प्रेरणादायकद्वारेण विचारं प्रकटीकुर्वन्ति। अहम् आह्वानं करोमि अनिल चौबे बक्सरिया महोदय आगत्य स्वविचारं गीतद्वारेण प्रकटीकुर्वन्तु। डॉक्टर अनिल कुमार चौबे बक्सरिया महोदय। राम महोदय, सर्वेषां कृते नमस्कारः। नमस्कारः। अद्य तु नमस्कार त्रिपाठी महोदय प्रेषितं निमन्त्रणं प्राप्तं मया। धन्यवादः। पुत्राविवाहस्य मम पार्श्वे अपि आगतवान्। आगमनं हार्दिक शुभकामना। 16 दिनाङ्के हार्दिक शुभकामना। 16 दिनाङ्के लखनऊ फरवरी मासे गीतम्। अद्य पूर्वं तु अहं महर्षि दयानंद अरविंद घोष कृते नमामि, प्रणमामि च। संस्कृतं मम जीवनं, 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 संस्कृतं मम जीवनं। पठामि संस्कृतं, लिखामि संस्कृतं, पठामि संस्कृतं, लिखामि संस्कृतं, वदामि संस्कृतं, संस्कृतं मम जीवनं, संस्कृतं मम जीवनं, संस्कृतं मम जीवनं। संस्कृतं मया ग्रतस्तु, संस्कृतमस्तु पृष्ठतः, संस्कृतं सर्वतस्तु, संस्कृतमध्ये वसाम्यहम्। संस्कृतं मम जीवनं, संस्कृतं मम जीवनं, संस्कृतं मम जीवनं, संस्कृतं मम जीवनं। संस्कृतेः संस्कृतिः गेया,
संस्कृते सकला कला संस्कृते सर्वं शास्त्रम् संस्कृते किं न वेद्यते संस्कृतं मम जीवनं संस्कृतं मम जीवनं संस्कृताय जीवनं संस्कृताय जीवनं संस्कृतस्य प्रचाराय नैजं सर्वं ददाम्यहम् संस्कृतेः च सदा भक्ति वन्दे संस्कृतमातरम् संस्कृताय जीवनं जीवनाय संस्कृतं संस्कृताय जीवनं जीवनाय संस्कृतं संस्कृतं मम जीवनं संस्कृतं मम जीवनं संस्कृतं मम जीवनं संस्कृताय जीवनं संस्कृतं मम जीवनं संस्कृतं मम जीवनं। जयतु भारतम जयतु संस्कृतम। अति सुंदरम गीतम संस्कृताय जीवनम जीवनाय संस्कृतम। संस्कृतं विना जीवनं व्यर्थम। यदि वयं न प्रवाहरूपेण वदामः संस्कृतं सम्प्रति अपि न वदामः, कारणं वयं जानीमः सम्प्रति संस्कृत भाषायाः कृते स्वर्णकालः। सर्वत्र संस्कृत भाषायाः उत्थानस्य कृते कार्यं भवति। सम्प्रति केंद्र सरकार वा उत्तर प्रदेश सरकार वा अन्य सरकार संस्कृतं प्रति ध्यानं सम्यक् रूपेण प्रददति इति अस्माकं कृते गौरवस्य विषयः। परन्तु अस्माकं कर्तव्यं किम् इति अपि चिन्तनं केवलम् अनिल सिंह महोदय चिन्तनं करिष्यति वा धर्मेन्द्र प्रति त्रिपाठी महोदय करिष्यति वा अन्य अत्र ये सदस्याः सन्ति ते एव करिष्यन्ति न। अन्य जनाः केन प्रकारेण अस्य अभियानस्य उद्देश्यस्य कृते आगन्तुं शक्नुवन्ति, कथम् आगन्तुं शक्नुवन्ति, वयं किं कर्तुं शक्नुमः संस्कृत भाषायाः कृते, एतस्य कृते अपि विचारणीय प्रश्नः इति अस्माकं सौभाग्यः। निरन्तरं संस्कृत संभाषण शिबिरं प्रचलति। महापुरुषस्य उपरि प्रचलति। वयं ज्ञानम् अपि प्राप्तं सम्यक् रूपेण सम्प्रति वयं कुर्मः, अग्रे अपि करिष्यामः। परन्तु इति अस्माकं सौभाग्यः। अस्माकं योगदानं किं भवितुं शक्नोति। अत्र तु अनेके संस्कृतानुरागिणः सन्ति, संस्कृत प्रेमिणः सन्ति, संस्कृत व्याख्यातारः सन्ति, न शिक्षकाः सन्ति, न शोध छात्राः सन्ति। अतएव संस्कृत परिवारस्य निर्माणं कृत्वा यदि वयं मिलित्वा कार्यं करिष्यामः तर्हि नास्ति सन्देहः, अवश्यमेव सम्पूर्ण भारतवर्षस्य जनाः संस्कृतं वदिष्यन्ति। कथितमस्ति न वदिष्यन्ति संस्कृतं हि सम्यक् 10 दिवसेषु एव भवन्तः। जयतु जयतु संस्कृतं वदन्तु, प्रचारयन्तु भो श्रीमन्तः। संभाषणम् अत्र कुर्वन्तु, भीति लज्जा मद्य त्यजन्तु। अत्र वदन्तु तत्र वदन्तु, गृहे सदा संस्कृतं वदन्तु। कः कथयति संस्कृत भाषा कठिना क्लिष्टा। ऐसा भाषा न क्लिष्टा अस्ति न कठिना अस्ति। केवलं प्रति शिबिरे भवत्य आगच्छन्तु। व्याकरणम् अपि आवश्यकता नास्ति, न शब्दरूप धातुरूप अपि आवश्यकता नास्ति। परन्तु धार्मिक ग्रन्थानाम् अध्ययनस्य कृते, विशेष रूपेण ज्ञानस्य कृते व्याकरणम् अपि ज्ञानम् आवश्यकम्, अभ्यासः अपि आवश्यकम्। मम मित्रं निरन्तरं कथयति धार्मिक ग्रन्थानाम् अध्ययनं वयं करिष्यामः तर्हि तु अस्माकं जीवनं सम्यक् जीवनं भविष्यति। अतएव अरविंद घोषस्य महोदयः आदर्शरूपेण अस्माकं मध्ये सन्ति। एते मम न मित्राणि विचारं प्रकटीकृतवन्तः। अहम् अति प्रसन्नोऽस्मि। इतः अनन्तरम् अस्माकं मध्ये यदि कोऽपि विशिष्ट अतिथयः ये न व्याख्यातारः सन्ति, व्याख्यान अत्र महाविद्यालयस्य व्याख्यातारः सन्ति अस्माकं मध्ये इति गौरवस्य विषयः। रागिनी वर्मा महोदया संस्कृत विभागाध्यक्षा भूत्वा अपि सम्यक् रूपेण संस्कृतं वदन्ति। अत्र अन्ये व्याख्यातारः सन्ति। यदि कोऽपि स्वयमेव किञ्चित् वक्तुम् इच्छन्ति, अहं हृदयेन आह्वानं करोमि, आगत्य किञ्चित् वक्तुं शक्नोति। पिण्टु महोदय, यदि कोऽपि विशेष रूपेण अत्र अस्माकं मध्ये अस्ति
यदि किञ्चित् विचारं प्रकटीकरिष्यन्ति तर्हि अहं हृदयेन आह्वानं करोमि। लीना चौहान यदि कोऽपि अस्ति? उषा यादव, डॉक्टर उषा यादव तु उक्तवती हिंदी विभागे कार्यरता प्रोफेसर सा तु सम्यक् रूपेण उक्तवती। इदानीं तु कोऽपि न इच्छति महोदय। कोऽपि न वक्तुम्। अच्छा, सुन्दरम्, अति सुन्दरम्। तत्पश्चात् मम मित्रस्य अनिल सिंह महोदयस्य एकं संस्कृत गीतं भविष्यति। डॉक्टर अनिल सिंह महोदयस्य एकं गीतम्। संस्कृत गीतम् अस्ति भारते संजाता वयम् इति सौभाग्यमस्माकम्। भारते संजाता वयम् इति सौभाग्यमस्माकम्। भावन राष्ट्रं भावय श्रेष्ठम् जननमपि दुर्लभमत्र दैवमपि सिद्ध्यति यत्र कर्मफलापेक्षाहीनाः धर्मनिष्ठाः कर्ममुखेन भारते संजाता वयम् इति सौभाग्यमस्माकम्। पावन राष्ट्रं भावय श्रेष्ठम् अस्मासु नास्ति च भेदः अस्मासु नास्ति च वादः भिन्नमतम् एकीकृत्य संगच्छेमहि संवदेमहि संगच्छेमहि संवदेमहि हिंदु संजाता सर्वे वयम् अस्माकं पुण्यं पावन राष्ट्रं भावय श्रेष्ठम्। मम जननी भारत माता पुत्रोऽहं सेवा कर्ता एवमेव कृत्वा भावं सत्यं वदामः चरामः धर्मम्। भारत संजाता वयम् इति सौभाग्यमस्माकम्। पावन राष्ट्रं भावय श्रेष्ठम्। धन्यवाद। जयतु संस्कृतम जयतु भारतम। अति सुंदरम प्रेरणादायक गीतम। वयम् अति प्रसन्नाः स्मः। अस्य अभियानस्य तु नेतृत्वं करोति डॉक्टर अनिल सिंह महोदय। कथं न अस्माकं शिबिरम् अति सम्यक् रूपेण भविष्यति। अत्र न केवलं डॉक्टर अनिल सिंह महोदय अस्ति, अस्माकं मध्ये धर्मेंद्र प्रति त्रिपाठी महोदय अस्ति, अनिल चौबे महोदय अस्ति, डॉक्टर लीना चौहान महोदय अस्ति, डॉक्टर रागिनी वर्मा महोदय अस्ति, डॉक्टर उषा यादव। सा कथयति अत्र सम्यक् रूपेण संस्कृत भाषायाः श्रवणं भवति, वार्तालापं भवति, अतएव अहं श्रवणस्य कृते आगच्छामि। एषा राजकीय महाविद्यालयस्य कन्या महाविद्यालयस्य शिक्षिका अस्ति, हिंदी प्रोफेसर, परन्तु सा आगच्छति इति अस्माकं कृते गौरवस्य विषयः। अहम् अनुरोधं करोमि अस्य अभियानस्य राष्ट्रीय संयोजकः यः संयोजन कार्ये निपुणाः सन्ति अस्माकं मध्ये मम शिष्य इति मम कृते गौरवस्य विषयः पिंटू कुमारः आगत्य धन्यवाद ज्ञापनं करिष्यति। सर्वेभ्यो नमो नमः इति वयं सर्वस्य कृते अति प्रशस्य विषयः अस्ति। अद्य अस्माकम् आधुनिको भव संस्कृतं वद अभियान अंतर्गते निरन्तरम् 28तमं शिबिरस्य महर्षि श्री अरविंद घोषस्य स्मृतो आयोजितम् उद्घाटन समारोह अस्ति। अद्य
सम्यक् रूपेण उद्घाटन समारोहः अभवत् इति निरन्तरं शिबिरं कथं प्रचलति इत्यस्य पृष्ठतः न केवलं मानसिक संकल्पः वर्तते अपि तु अनेकाः जनानां तपं बलम् आवश्यकम् अस्ति। तेषु यदि अहं वदामि, अस्य अभियानस्य प्रधान शिक्षकरूपेण उपस्थितः आदरणीयः डॉक्टर अनिल कुमार सिंह महोदयः। एषः महोदयः उत्तर प्रदेश सर्वकारे सचिवरूपेण गृहविभागे उपस्थितः, तथापि प्रथम शिबिरतः अद्य शिबिरपर्यन्तं निरन्तरं समयं ददाति। अतः अहं सम्पूर्ण शिबिरपक्षतः भवन्तं प्रति सहृदयेन साधुवादं धन्यवादं करोमि। इतः पश्चात् अस्य अभियानस्य राष्ट्रीय अध्यक्षः, अभियानस्य प्रशिक्षक महोदयः, मम संस्कृतस्य प्रथम गुरुवर्यः आदरणीय डॉक्टर मुकेश कुमार ओझा महोदयः। अहं सम्पूर्ण पक्षतः भवन्तं प्रति साधुवादं धन्यवादं ज्ञापनं करोमि महोदय। भवान् सर्वदा शिबिरस्य उपरि चिन्तनं करोति। अहं पुनः पुनः साधुवादं ज्ञापनं करोमि महोदय। अस्य अभियानस्य शिक्षकरूपेण उपस्थितः आदरणीय धर्मेन्द्र त्रिपाठी महोदयः। अहं सम्पूर्ण शिबिरपक्षतः भवन्तं प्रति अपि साधुवादं धन्यवादं करोमि। अस्य अभियानस्य राष्ट्रीय संयोजिका महोदयः आदरणीय डॉक्टर रागिनी वर्मा महोदयः। अस्य अभियानस्य राष्ट्रीय उपाध्यक्ष महोदय आदरणीय डॉक्टर नीना चौहान महोदयः, आदरणीय उग्रनारायण झा महोदयः, रक्षक रूपेण डॉक्टर अनिल कुमार चौबे महोदयः इति अस्माकं संस्कृत गीतकारः अस्ति। सर्वेषां प्रति अहं हृदयेन साधुवादं धन्यवादं करोमि। यः नूतन शिबिर सदस्यः अस्ति तासां प्रति अहं विशेष रूपेण निवेदनं करोमि। अद्य तु उद्घाटन समारोहः अस्ति, श्वः सम्यक् रूपेण पाठनदानं भविष्यति। अतः श्वः अपि 21 दिनाङ्कपर्यन्तं निश्चयेन आगच्छन्तु। अन्य शिबिर सदस्याः प्रति अहं विशेष रूपेण आभारी अस्मि। अहं पुनः पुनः साधुवादं धन्यवादं सर्वेषां करोमि। जयतु संस्कृतं, जयतु भारतम्। डॉक्टर लीना चौहान महोदय ऐक्यमन्त्रं प्रस्तुतीकरिष्यति। आम् महोदय। यं वैदिकामन्त्रदृशः पुराणः इन्द्रं यमं मातरिश्वानमाहो वेदान्तिनो निर्वचनीयमेकं यं ब्रह्मशब्देन विनिर्दिशन्ति शैवायमीशं शिव इत्यवोचन् यं वैष्णवा विष्णुरिति स्तुवन्ति बौद्धस्तथार्हन्निति बौद्धजैन सतश्री अकालेति च सेक संता शास्त्रेति केचित् प्रकृति कुमारा स्वामीति मातेति पितेति भक्त्या यं प्रार्थयन्ते जगदीशतारं स एक एव प्रभुरद्वितीयः स एक एव प्रभुरद्वितीयः। ओम शांति शांति शांति। जय भारत। अति सुंदरम अष्टविंशतितमं शिबिरं महर्षि अरविंद घोषस्य स्मृतौ अंतर्राष्ट्रीय अंतर्जालीय संस्कृत संभाषण शिबिरम्। अस्मिन् शिबिरे ये सदस्याः उपस्थिताः सन्ति, विशेष रूपेण ये न विशिष्ट रूपेण आगताः सन्ति, अहं हृदयेन आभारं व्यक्तं करोमि। कारणं यदि वयम् अस्मः, वयं सर्वे संस्कृतज्ञाः मिलित्वा कार्यं कुर्मः करिष्यामः तर्हि अवश्यमेव सम्पूर्ण भारतवर्षे न अपि तु सम्पूर्ण विश्वे अवश्यमेव संस्कृत भाषायाः उत्थानं भविष्यति। संस्कृत सर्वे जनाः वदिष्यन्ति। कारणम् अस्य